वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं स्रष्टृरूपाय सर्वेश्वराय हे कृष्ण त्वां भजाम्यहम् नाममालां प्रवक्ष्यामि सर्वपापविनाशकम् स्रष्टाक्षितिशः पापहरः कुसुमः मानसः विभुः आनन्दो माधवो वैद्यः कारणं कर्ता विकर्ता गहनो गुहो निवासः मङ्गलं जय मङ्गलम् व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः परवट्ठिः परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः श्रीहरिं हृदयवासं चिन्तयामि सदा विभुम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं स्रष्टृरूपाय सर्वेश्वराय हे कृष्ण त्वां भजाम्यहम् नाममालां प्रवक्ष्यामि सर्वपापविनाशकम् रामो विरामो विरतो मार्गो नेयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः शरणागतरक्षायै विष्णुं वन्दे जगत्पतिम् वैकुण्ठः पुरुषप्राणप्रणदप्रणवपृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः रक्ष मां मुरविद्वेषिन् सर्वलोकहितैषिणे ऋतुः सुदर्शनकालः परमेष्ठी परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः अच्युताय नमस्तुभ्यं अखण्डानन्ददायका विस्तारस्थावरस्थाणुप्रमाणं बीजमव्ययम् अर्थोऽयनर्थो महाकोशो महाभोगो महाधनः कमलाकान्तरूपाय नमस्ते परमात्मने वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं स्रष्टृरूपाय सर्वेश्वराय हे कृष्ण त्वां भजाम्यहम् नाममालां प्रवक्ष्यामि सर्वपापविनाशकम् अनिर्विण्णः स्थविष्टो यद्भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्रीक्षमक्षामः समीहनः सर्वसिद्धः प्रदातारं केशवं प्रणमाम्यहम् यज्ञैज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् ज्ञानमुद्रारूपाय गोविन्दाय नमो नमः वृषभो वृषभकामः कामदकान्तः कृतागमः अनिर्देश्य वपुर्विष्णुवीरो अनन्तः धनञ्जयः इति नाम शतकं तृतीयं पूर्णं भक्तिदायकम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं विश्वाकारं गगनसदृशं मेघवर्णं
मेघवर्णं शुभाङ्गं सृष्टरूपाय सर्वेश्वराय हे कृष्ण त्वां भजाम्यहम् नाममालां प्रवक्ष्यामि सर्वपापविनाशकम् नूतुः समस्तः सुतिनो भवन्तु श्रीकृष्णार्पणमस्तु। वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गम् सृष्टरूपाय सर्वेश्वराय हे कृष्ण त्वां भजाम्यहम् नाममालां प्रवक्ष्यामि सर्वपापविनाशकम्। स्रष्टाक्षितिश पापहर कुसुम मानस विभुः आनन्दो माधवो वैद्यः कारणं कर्ता विकर्ता गहनो गुहो निवास मङ्गलं जय मङ्गलम्। व्यवसायो व्यवस्थान संस्थं स्थानगो ध्रुवः परर्थि परमस्पष्ट पुष्ट अपुष्ट अशुभेक्षणः श्रीहरिं हृदयवासं चिन्तयामि सदा विभुम्। वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गम् सृष्टरूपाय सर्वेश्वराय हे कृष्ण त्वां भजाम्यहम् नाममालां प्रवक्ष्यामि सर्वपापविनाशकम्। रामो विरामो विरतो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः शरणागतरक्षायै विष्णुं वन्दे जगत्पतिम्। वैकुण्ठः पुरुषः प्राणः प्रणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः रक्ष मां मुरविद्वेषिं सर्वलोकहितैषिणे ऋतुसुदर्शनकालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः अच्युताय नमस्तुभ्यं अखण्डानन्ददायक स्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थो येनर्थो महकोशो महाभोगो महाधनः कमलाकान्तरूपाय नमस्ते परमात्मने। वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गम् सृष्टरूपाय सर्वेश्वराय हे कृष्ण त्वां भजाम्यहम्
नाममालां प्रवक्ष्यामि सर्वपापविनाशकम् अनिर्विण्णः स्थविष्ठो यात्भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमक्षामः समीहनः सर्वसिद्धे प्रदातारं केशवं प्रणमाम्यहम् यज्ञैज्यो महेज्यश्च क्रतुः सत्रं शताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् ज्ञानमुद्रारूपाय गोविन्दाय नमो नमः वृषभो वृषभः कामः कामदकान्तः कृतागमः अनिर्देश्य वपुर्विष्णुः वीरो येनन्तः धनञ्जयः इति नामा शतकं तृतीयं पूर्णं भक्तिदायकम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गम् स्रष्टृरूपाय सर्वेश्वराय हे कृष्ण त्वां भजाम्यहम् नाममालां प्रवक्ष्यामि सर्वपापविनाशकम् नुगः समस्तः सुखिनो भवन्तु श्रीकृष्णार्पणमस्तु।